नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनिश्चरम्। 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 नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भुतं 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 तं नमामि शनिश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भुतं। मार्तण्डसम्भुतं तं नमामि शनिश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भुतं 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 तं नमामि शनैश्चरम्। नीलाजनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भुतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भुतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं। चन्दनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भुतं तं नमामि शनिश्चरम्। नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भुतं।